सो आरम्भं कुर्मः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सर्वं कुशलं तत्र? आम् आम् श्रूयते वा मम ध्वनिः? आम् अस्तु तर्हि अहम् अन्येषां परिचयं कारयामि। अस्तु वा? तत्र तेन भवन्तः अपि ज्ञातुं शक्नुवन्ति। तत्र पश्यामः। अस्तु अस्तु हरि ओम् हरि ओम् हरि ओम् हरि ओम् हरि ओम् हरि ओम्। अत्र युवगणस्य कश्चित् वर्गः प्रवर्तते भानुवासरे। तत्र कालेज् मध्ये पठन्ति किल, साफल् समापितवन्तः अनन्तरं कालेज् मध्ये पठन्ति, तेषां कृते वर्गः। सत्यम् आन् पेपर् तत्र 10 जनाः सन्ति, परन्तु सर्वदा सर्वे न आगच्छन्ति। एग्जामिनेशन्स् प्रोजेक्ट् रिपोर्ट् इत्यादिकं भवति, परन्तु ते सर्वे तत्र ध्वनिमुद्रणं भवति किल, तद् मुद्रा पश्यन्ति। अनन्तरम् अत्र प्राक् प्रगतवर्गः इति, प्री अड्वान्स्ड् क्लास् इति, अड्वान्स् इति न वदामः किमर्थं वयं तत्र न स्मः, तदर्थं तत् पूर्वतन स्तरः इति प्राक् प्रगतवर्गः इति वदामः। अत्र जनद्वयम् अस्ति, एतयोः परिचयं कारयामि। निखिला इति, एषा तु अत्र आगच्छन्तु, द्रष्टुं शक्नुवन्ति। ओहायो स्टेट् मध्ये पठति, तत्र मालिक्युलर् जेनेटिक्स् विषये कुर्वती अस्ति। अनन्तरं ऋषभः तु अधुनापि 12th ग्रेड् मध्ये अस्ति, परन्तु कालेज् गच्छति। कुत्र गच्छति ऋषभ कालेज्? I have not committed, but University of Maryland. UMD गच्छति भवान्? अस्तु अस्तु सम्यक्, UMD गच्छति। सो निखिला तु CSC OSU, ओहायो स्टेट् यूनिवर्सिटी कोलम्बस्, तत्र पठति। अनन्तरं एतौ द्वौ सम्यक् रीत्या संस्कृतं वदतः, न केवलं तद् श्लोकान् दद्मः, श्लोकस्य तत्र अन्वयः इत्यादिकं कर्तुं शक्नुवन्ति तत्र। सो तथा न केवलम् एतौ, अन्येपि सन्ति। सो अत्र फ्रीमाण्ट् इति केन्द्रम्, अत्रत्य कैलिफोर्निया मध्ये, न जानामि भवन्तः कैलिफोर्निया, नार्दर्न् कैलिफोर्निया जानन्ति किल, सान् होसे, कूपर्टिनो न जानन्ति? अस्तु। सो सान् फ्रान्सिस्को समीपे भवति। अत्रत्य कार्यकर्तॄणां मेलनम् आसीत्, एते सर्वे अत्र। अत्र चन्द्रशेखरः इति प्रौढशिक्षणगणस्य कार्यकर्ता। सो एवं, हे उत्कर्ष आगच्छतु, पश्यतु। सो उत्कर्षः इति, एषः अपि साफल् अलम्नाय् अस्ति। एषः तु अधुना 10मे वर्गे पठति, गतवर्षे मेधाशिबिरम् आगतवान् एषः। सो निखिला इति ओहायो स्टेट् मध्ये पठति। अनन्तरं ऋषभः 12th ग्रेड् मध्ये अस्ति। अस्तु, तदेव वक्तुम् इष्टवान्। अस्तु, गच्छतु, मिलामः। एषः तु विजय महोदयः, अत्रत्य फ्रीमाण्ट् संयोजकः एषः। अस्तु, तर्हि वयं किञ्चित् पठामः, पठित्वा। अस्तु, एवं कुर्मः। अद्य एकं तत्र यथा वयम् अन्वयक्रमेण पठामः किल, एकः श्लोकः अहं वदामि, कृपया भवन्तः लिखन्तु। अस्ति वा तत्र लेखनपुस्तकम्, अनन्तरं तत्र किं वदामि, लेखनी च? वदामि वा? दानं भोगो नाशस्त्रिस्रः, दानं भोगो नाशस्तिस्रः, दानं भोगो नाशस्तिस्रः, गतयो भवन्ति वित्तस्य,
श्लोकस्य अर्धभागः पुनः वदामि दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य अनन्तरं द्वितीयार्धः तत्र यो न ददाति न भुङ्क्ते यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् पुनः वदामि वा दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् अस्तु लिखितवन्तः वा दर्शयामि वा अस्तु दर्शयामि किम् आम् अस्तु दर्शयतु तर्हि दर्शयामि अस्तु द्रष्टुं शक्नुवन्ति दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् भवति न भवेत् अस्तु वा तर्हि तत्र किं भवान् कति दोषाः भवतः ऋषभ -0.1 एकः दोषः अस्तु निखिले -0.2 2 अभवत् वा अस्तु चिन्ता नास्ति पदच्छेदं कुर्मः पदच्छेदं कथं भवति ऋषभ भवान् करोति वा प्रथमपादस्य पदच्छेदं करोतु आम् दानं दानम् अकारान्तः पुल्लिङ्गः दानशब्दः द्वितीया विभक्ति एकवचनम् अत्र तु किं भवति प्रथमं तु नपुंसकलिङ्गशब्दः अकारान्तः नपुंसकलिङ्गः दानशब्दः सो दानम् इति भवति अत्र तु प्रथमा विभक्ति एकवचने अस्ति प्रथमा विभक्ति न तु द्वितीया विभक्ति प्रथमा विभक्ति सो अस्तु वा सो दानं किमर्थं प्रथमा विभक्ति अनन्तरं चिन्तयामः अस्तु वा द्वितीयपदं किम् भोगो तत्र तु भोगः इति भवति तत्र तु विसर्गसन्धिः भोगः अनन्तरं तृतीय तत्र ना इति नकारः अस्ति तदर्थमेव विसर्गस्य स्थाने ओ इति भवति भोगो इति भवति भोगः इति सन्धिरहितं पदं तत्र किं जातम् इदानीं दानं भोगः अनन्तरं नाशः तिस्रः इति तत्रापि सो नाशः इति अस्ति विसर्गः तिस्रः तत्र प्रथमम् अक्षरं किं तकारः तेन किं भवति यदा विसर्गः भवति विसर्गस्य अनन्तरं तकारः भवति तत्र विसर्गस्य स्थाने
सकारः आगच्छति नाशस् इति अभवत् अस्तु वा नाशः तिस्रः इति भवति पुनः तत्र तिस्रः तिस्रो अनन्तरं किम् अस्ति तिस्राः न तिस्रः तत् तिस्रः एव तिस्रः इति सो तत्र नाशः कीदृशः शब्दः तत्र कीदृशं पदम् आकारान्तः पुल्लिङ्गः नाशशब्दः प्रथमविभक्ति एकवचनं यथा भोगः अपि तथैव आम्। भोगशब्दः प्रथमा एकवचनम् अत्र नाशशब्दः प्रथमा एकवचनं तिस्रः अकारान्तः पुल्लिङ्गः तिस्रशब्दः प्रथमविभक्ति एकवचनं न तत्र तु त्रि इति शब्दः त्रि इति अस्ति किल यथा एकं द्वे त्रीणि त्रि इति शब्दः तत्र तु तत्र किं वदति सम्यक् एव तत्र प्रायः त्रि इत्येव शब्दः सो इकारान्तः तत्र इकारान्तः स्त्रीलिङ्गः त्रि शब्दः तत्र अनन्तरं तत्र प्रथमा विभक्तिः बहुवचनम् अत्र तु बहुवचनं भवति अस्तु वा तत्र इकारान्तः स्त्रीलिङ्गः सत्यम् इकारान्तः स्त्रीलिङ्गः त्रि इति शब्दः तिस्रः इति प्रथमा विभक्ति द्वितीया विभक्ति तिस्रः अनन्तरं तिसृभिः तिसृभ्यः तिसृभ्यः तिसॄणां तिसृषु इति तत्र रूपाणि भवन्ति अस्तु वा सो त्रि इति शब्दः त्रि इति इकारान्तः स्त्रीलिङ्गः त्रि शब्दः प्रथमा बहुवचनं सो त्रि शब्दः तु सर्वदा बहुवचने भवति एकवचने द्विवचने रूपाणि न सन्ति अस्तु वा सो एकम् इति यदस्ति तस्य एकवचने एव रूपाणि भवन्ति एकः एकम् एकेन तथा अनन्तरं द्वि इति अस्ति किल तद् द्विवचने एव भवति रूपाणि त्रिषु लिङ्गेषु अपि परन्तु त्रित आरभ्य त्रि चतुर्शब्दः पञ्चशब्दः पञ्चमशब्दः इत्यादिकं बहुवचने एव भवति अस्तु वा सर्वदा तिस्रः अस्तु इदानीं किं जातं दानं भोगः नाशः तिस्रः अनन्तरं गतयो तत्रापि गतयः इति भवति तत्रापि गतयो अनन्तरं किम् अक्षरं भ सो तदर्थमेव पुनः विसर्गस्य स्थाने ओ इति आगतं गतयः अनन्तरं भवति गतयः भवति तिस्रः गतयः भवति इति अस्ति वा भवन्ति गतयः भवन्ति वित्तस्य इति अस्ति तो तर्हि गतयः कीदृशं पदम् आकारान्तः पुल्लिङ्गः गतयः शब्दः इकारान्तः स्त्रीलिङ्गः गतिशब्दः गच्छति गतिः गति गतयः यथा मतिः मति मतयः इकारान्त स्त्रीलिङ्गशब्दः तत्र किं भवति प्रथमा विभक्तिः बहुवचने गतयः इति भवती वदतु निखिले भवन्ति कीदृशं पदम् क्रियापदं भूधातुः भूधातुः लट्लकारः परस्मैपदी वा आत्मनेपदी वा अथवा उभयपदी वा परस्मैपदी परस्मैपदी धातुः सकर्मकः वा अकर्मकः वा सकर्मकः अकर्मकः पालकः भवति पालकः किं भवति उत्तरं नास्ति तर्हि अकर्मकः धातुः अस्तु अनन्तरं कः लकारः लट्लकारः
कः पुरुषः? प्रथमपुरुषः हा, बहुवचनं बहुवचनरूपं प्रथमं भवन्ति इति। अस्तु वा? अनन्तरं पदं भवन्ति वित्तस्य वित्तस्य कीदृशं पदम्? अकारान्त पुंलिङ्गः वित्तशब्दः प्रथमविभक्ति न षष्ठी एकवचनं षष्ठी एकवचनं, परन्तु पुल्लिङ्गशब्दः नास्ति, नपुंसकलिङ्गशब्दः वित्तम् इति। यथा वाहनं, परन्तु अकारान्तः नपुंसकलिङ्गः वित्तशब्दः षष्ठी विभक्तिः बहुवचनम्। अस्तु वा? तर्हि भवती तत्र तृतीय पादस्य पदच्छेदं करोतु। यः यो यः, तत्रापि यः न इति अस्ति नकारः, तदर्थमेव तत्र विसर्ग सन्धिः। यो यः न ददाति न भुङ्क्ते भुङ्क्ते इति अस्ति। एकैकं पदं स्वीकृत्य पदपरिचयं कारयतु। यः अकारान्त पुंलिङ्गः शब्दं न जानामि। यद् शब्दः दकारान्तः पुल्लिङ्गः यद् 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 शब्दः यः यौ ये यं यौ यान् येन याभ्यां यैः तथा तथैव समानशब्दः स्त्रीलिङ्गे अपि भवति नपुंसकलिङ्गे अपि भवति। स्त्रीलिङ्गे किं भवति? या ये याः यां ये याः तथा यया याभ्यां याभिः। अनन्तरं नपुंसकलिङ्गे यत् शब्दः यत् ते यत् ये यानि यत् ये यानि तथा। अस्तु, तो यः इति दकारान्तः पुल्लिङ्गः यत् शब्दः प्रथमा विभक्तिः एकवचनम्। अनन्तरं न इति कीदृशं पदम्? अव्ययम्। अस्तु, ददाति दा धातुः दा इति धातुः परस्मैपदी तत्र तु उभयपदी अस्ति। ददाति उभयपदी, परन्तु अत्र तु परस्मैपदी रूपं, परन्तु उभयपदी धातुः। सकर्मकः अकर्मकः? सकर्मकः सकर्मकः। उदाहरणं पिता ददाति, पिता पुत्राय किं ददाति? पिता पुत्राय धनं ददाति, उदाहरणम्। अस्तु, कः लकारः? लट्लकारः प्रथमपुरुषः एकवचनम्। अस्तु, अनन्तरं पदं किं? न इति तत्र। सो न इत्युक्ते पुनः तत्र कीदृशं पदं भवति? अव्ययम्। अव्ययम्। अव्ययं भवति तत्र। अस्तु, अनन्तरं किम् अस्ति? भुङ्क्ते। भुङ्क्ते इति अस्ति। सो भुङ्क्ते इति कीदृशं पदम्? अकारान्त नपुंसकलिङ्गं भुङ्क्त शब्दः। तत्तु भुङ्क्ते इति क्रियापदं। क्रियापदं भवति। भुज् इति तत्र धातुः। भुज् इति धातुः परस्मै तत्र तत्र उभयपदी धातुः। उभयपदी इत्युक्ते तत्र उभयपदी तत्र तत्र भोजनम् इत्यत्र तत्र तत्र एवं भवति। किं भवति? आत्मनेपदी धातुः भवति भुङ्क्ते इति। अस्तु वा? सो तत्रापि तत्र सकर्मकः धातुः परस्मैपदी। अनन्तरं लट्लकारः, लट्लकारे प्रथमपुरुषः एकवचनान्तः। भुङ्क्ते इत्युक्ते खादति, भोजनं करोति इति अर्थः। अस्तु वा? अनन्तरं भवान् वदतु ऋषभ। न भुङ्क्ते, अनन्तरं तस्य
तस्य कीदृशं पदम्? अकारान्तः नपुंसकलिङ्ग सो तत्र किं भवति? अकारान्तः अस्ति, यथा यद् तथा तद्। दकार दकारान्तः नपुंसकलिङ्गः, तद् शब्दः षष्ठी बहुवचनं। सो तत्र तद् इति किमर्थं नपुंसकलिङ्गशब्दः, किमर्थं पुल्लिङ्गशब्दः नास्ति? किमर्थम् इत्युक्ते पूर्वं किम् अस्ति? वित्तस्य इति अस्ति। वित्तस्य इति, वित्तम् इति नपुंसकलिङ्गशब्दः। सो तस्य विशेषणम् एतद्, तस्य इति। सो तदर्थमेव नपुंसकलिङ्ग दकारान्तः नपुंसकलिङ्गः, तद् शब्दः षष्ठी एकवचनम्। अस्तु, अनन्तरं तृतीया तृतीया। वदतु कीदृशं पदम्? इकारान्तः पुल्लिङ्गः इकारान्तः नास्ति, आकारान्तः स्त्रीलिङ्गः, तृतीया शब्दः, तृतीया शब्दः, आकारान्तः स्त्रीलिङ्गः, तृतीया शब्दः। आकारान्तः स्त्रीलिङ्ग तृतीया शब्दः प्रथमा विभक्ति एकवचनं। सत्यं, तृतीया। अनन्तरं गतिर्भवेत्। गतिः भवेत्। अत्र किम् अस्ति? गतिः इति अस्ति, अनन्तरं तत्र भवति इति अस्ति। सो गतिः तत्र इः इति अस्ति, तदर्थमेव तत्र किं जातं? गतिर्भवेत् इति अस्ति, तत्र रेपः आगतः। सो गतिः कीदृशं पदं? क्रियापदं। क्रियापदं नास्ति। गतयः इदानीं कृतवान् किल? इकारान्तः स्त्रीलिङ्गः गतिशब्दः, प्रथमा विभक्ति बहुवचनं गतयः। अत्र भवेत्। नो, गतयः प्रथमा विभक्ति बहुवचनं, गतिः गतिः इति कीदृशं पदम्? इकारान्तः पुल्लिङ्गः स्त्रीलिङ्गः। इकारान्तः स्त्रीलिङ्गः गतिः शब्दः। का विभक्तिः? गतिः प्रथमा विभक्तिः बहुवचनं। बहुवचनं वा एकवचनं? भोः, एकवचनं। अहं किम् उक्तवान्? प्रथमपादे किम् अस्ति? गतयः इति अस्ति किल? तिस्रः गतयः, गतयः इति बहुवचने अस्ति, गतिः इति एकवचने। अवगतम्? You are able to hear me, right? Properly? Okay. अहं किम् उक्तवान्? गतिः गति गतयः, यथा मतिः मती मतयः, इकारान्तः स्त्रीलिङ्गः गतिशब्दः, गतिः गति गतयः, गतिः इति एकवचने, गतयः इति बहुवचने। अस्तु वा? सो प्रथमपादे गतयः इति अस्ति बहुवचने, अन्तिमपादे अत्र गतिः इति एकवचने अस्ति। अस्तु वा? किमर्थं? तत्र तिस्रः गतयः बहुवचनम्, अत्र तृतीया गतिः इत्युक्ते थर्ड गतिः इति अस्ति। अवगतम्? आम्। गतिः अनन्तरं किम् अस्ति? भवेत्। कीदृशं पदं भवेत् इति? क्रियापदं। कः धातुः? भूधातुः। किं पदं? परस्मैपदी, आत्मनेपदी, उभयपदी? परस्मैपदी। अस्तु, सत्यम्। अनन्तरं कः लकारः? लङ् लकारः। विधिलिङ्। गच्छेत्, भवेत्, लिखेत्, पठेत्, विद्यर्थे भावसूचक लकारः विधिलिङ्। तत्र विधिलिङ् लकारः। कः पुरुषः?
प्रथमपुरुष किं वचनं? वचनमहं विस्मरामि। एकवचनं। एकवचनं। ऋषभ, अद्य न खादितवान् वा? न आमामाम् You appear to be low on sugar. भवेत्, गच्छेत्, भवेत्, एकवचने भवति। अस्तु वा? अस्तु, इदानीं वयं पदानि कानि इति उक्तवन्तः। इदानीम् अर्थः कः इति चिन्तयामः। इदानीं क्रियापदं कति क्रियापदानि सन्ति? कति क्रियापदानि आहत्य श्लोके? निखिल कति क्रियापदानि? 4 कानि? भवन्ति, ददाति, भुङ्क्ते, भवेत्। भवेत् इति अस्ति। अस्तु वा? तर्हि सामान्यतया किम्? एकं वाक्यं नाम एकं क्रियापदम् इत्युक्ते एकं क्रियापदं भवति तर्हि एकं वाक्यम् इति अर्थः तत्र। सो प्रथमं भवन्ति इति अस्ति। भवन्ति, के भवन्ति अथवा कानि भवन्ति अथवा काः भवन्ति? गतयः भवन्ति। गतयः भवन्ति। कति गतयः भवन्ति? तिस्रः गतयः भवन्ति। तिस्रः गतयः भवन्ति। कस्य तिस्रः गतयः भवन्ति? वित्तस्य। वित्तस्य। ऋषभ, फॉलोइंग? आम्। अस्तु, वित्तस्य तिस्रः गतयः भवन्ति। वित्तस्य तिस्रः गतयः के भवन्ति? ऋषभ, भवान् वदतु। प्रश्नः कः? पुनः वदामि। वित्तस्य निखिला वदति वित्तस्य तिस्रः गतयः भवन्ति इति सा वदति। अहं पृच्छामि भवन्तं, वित्तस्य तिस्रः गतयः काः भवन्ति? दानं दानं भवन्ति। दानम् इति एकं। दानम् अनन्तरं किं? भोगः। भोगः, दानं भोगः। अनन्तरं किं? भवन्ति। No, तत् you have to say all three, right? एकमेव उक्त्वा भवन्ति इति वक्तुं न शक्नोति। एकमित्युक्ते एकवचनं भवति। भवन्ति इति बहुवचने अस्ति। तदर्थं किं वदामः? दानं, भोगः, नाशः च इति वक्तव्यम्। अवगतं? च इति योजयामः। पुनः कथं वदामः? कथम् अन्वयः भवति? भवन्ति इति क्रियापदम्। काः भवन्ति? गतयः भवन्ति। कति गतयः भवन्ति? तिस्रः गतयः भवन्ति। कस्य तिस्रः गतयः भवन्ति? वित्तस्य तिस्रः गतयः भवन्ति। वित्तस्य तिस्रः गतयः के भवन्ति? दानं। पूर्णवाक्यं। वित्तस्य तिस्रः गतयः दानं, भोगः, नाशः च इति भवन्ति। अवगतम्? अथवा we can पूर्वमेव तद् वदामः। किं वदामः? दानं, भोगः, नाशः च इति। You have to add इति तत्र। च and इति तत्र नास्ति श्लोके, वयं योजयामः। दानं, भोगः, नाशः च इति तिस्रः गतयः वित्तस्य भवन्ति। अवगतम्? आम्। वित्तस्य इत्युक्ते किम्? वित्तं नाम किम्? अहं न जानामि। धनं। वित्तं नाम धनं। धनम् अथवा सम्पत्। वित्तं, सम्पत् यत्किमपि भवतु। अस्तु वा? तत्र गतिः इत्युक्ते किम्?
गतिः इत्युक्ते किम्? Like movement. मूव्मेण्ट् अस्ति, परन्तु अत्र गतिः इत्युक्ते फेट् इत्यर्थे भवति. Ultimately what happens to it iti tatra. Astu va? So three things can happen to Kim, Dhanam. What are the three things? What are the three fates money can acquire over time? Prathamam kim asti? Danam. Danam ityukte kim? Vayam dadmah. दानरूपेण उदाहरणं भवन्तः इदानीं निखिला अस्ति, इदानीं बायोटेक् करोति, प्रायः डॉक्टर भवेत् अथवा बायोटेक्नोलॉजी साइंटिस्ट भवेत् अग्रे. Then she may have a lot of patents in her name. Entrepreneur भवेत् प्रायः. She will make lot of money. अनन्तरं सा किं करोति? संस्कृतभारत्याः कृते संस्कृतकार्यार्थं दानं करोति. तत्र अथवा ऋषभ भवतः आसक्तिः कुत्र अस्ति? इन मैथमेटिक्स अथवा फिजिक्स केमिस्ट्री तथा कुत्र अस्ति भवतः इंटरेस्ट? केमिस्ट्री. सो भवान् अपि बिग केमिस्ट्री भवेत् इत्यादिकं साइंटिस्ट भवेत् अथवा कार्यं कुर्यात्, भवान् अपि धनं प्राप्नोति, अनन्तरं संस्कृतकार्यार्थं धनं ददाति अग्रे when you become settled in life. So danam. So vittasya danam iti eka gatihi. Dvitiya gatihi ka? Bhoga. Bhoga ityukte kim? Enjoying, like enjoyment. Enjoying, exactly. So ityukte either you give it for good purpose athava bhavantah swa nimittam tasya upayogam kurvantu. Big house, big car, vacations, अथवा किं वदन्ति, branded clothes, किमपि चिन्तयतु तत्सर्वं. Have people work for you इत्यादिकं तथा भोगः इति. So दानम् इति एका गतिः, भोगः इति द्वितीया गतिः वित्तस्य. तृतीया गतिः किम्? नाशः. यदि भवान् दानं न करोति तस्य भोगः अपि न भवति, अन्ततो गत्वा किं भवति? वित्तस्य नाशः एव भवति. नाशः इत्युक्ते गवर्नमेंट may take away अथवा your relatives who they will be always looking after your money. I mean, have an eye on your money. They might take away, अथवा you may thieves can come and take it away, for example. Tatha. So evam gati trayam asti vittasya. Danam, bhogah, anantaram nashaha iti. Idanim kim asti? Bhavati vadatu. Dvitiyam kriyapadam kim? Nikhile? Dadati. Dadati. Kaha dadati? Yaha dadati. Yaha iti asti. So यदा कदापि तत्र यद् शब्दस्य रूपं किमपि भवति, पुल्लिङ्गे भवतु स्त्रीलिङ्गे भवतु नपुंसकलिङ्गे भवतु, तदा तद् वाक्यं सम्पूर्णं न भवति. यू गेटिंग माय पॉइंट? यत्र यद् शब्दः दकारान्तः यद् शब्दः पुल्लिङ्गे भवतु यः यौ ये, अथवा स्त्रीलिङ्गे भवतु या ये याः, अथवा स्त्रीलिङ्गे भवतु नपुंसकलिङ्गे भवतु यत् ये यानि, यदा तद् भवति तदा तद् वाक्यं सम्पूर्णं न भवति. किमर्थं? It is almost like saying adding someone. It's not complete, right? You have to add something in English also. Tatha atrapi yaha na dadati. It's not complete. Itukte you have to add something else. Dadati yaha na dadati iti ekam. Tatheva anandaram kriyapadam kim? Bhunkte. Bhunkte itukte तस्य भोगं न करोति, भोजनं न करोति इति अर्थः. तस्य इत्युक्ते तस्य उपयोगं न करोति इति, दानं न करोति, भोगमपि न करोति इति अर्थः. यः जनः
कोऽपि जनः अस्ति सः जनः तत्र दानं न करोति अनन्तरं तस्य हि वोंट एन्जॉय आल्सो केवलं संरक्षणं करोति तत्र किं भवति तदा किं भवति तृतीया गतिः तस्य इत्युक्ते तस्य जनस्य वित्तस्य तद् वित्तम् यदस्ति धनं तस्य का गतिः भवति तृतीया गतिः का नाशः इति भवति अवगतम् इत्युक्ते धनं भवति चेत् धनं दानरूपेण ददातु अथवा तस्य आत्म निमित्तं वा तस्य उपयोगं करोतु परन्तु द्वयमपि न करोति बैंक मध्ये वा अथवा अंडर पिलो वा स्थापयति तर्हि तस्य धनस्य अन्ततो गत्वा नाशः भवति अवगतम् अवगच्छन्ति अस्तु तर्हि श्लोकं वदामः एकवारं ऋषभ भवान् वदति वा श्लोकं वदतु दानं भोगो नाशस्तिस्रः गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् तृतीया गतिर्भवेत् अस्तु तत्र तिस्रो इति अस्ति तत्र तिस्रो इति वक्तव्यं दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् इति वा तर्हि भवती वदतु दानं भोगो नाशस्तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवेत् उत्तमम् इदानीं किं कुर्मः तत्र कानि अक्षराणि कति अक्षराणि सन्ति इति गणयामः अस्तु सो भवान् गणयति वा तत्र ऋषभ प्रथमपङ्क्त्यां कति अक्षराणि सन्ति अक्षरं नाम सिलबल रूपेण दा इति एकं दा नं अक्षरद्वयं तथा गणयतु धा नं भोगो नाशस्तिस्रो नव दानं द्वे तत्र अक्षरद्वयं भोगो तत्र चत्वारि नाश तत्र षड् तिस्रो द्वे पुनः अष्ट तत्र किम् अस्ति तत्र कश्चित् सुलभः उपायः स्वराः कति इति ज्ञातव्यं स्वराः सो दा तत्र एकः स्वरः नं तत्र एकः स्वरः अनन्तरं हो गः ना श स्तिस् स्तिस्रो स्ति तत्र स्रो आहत्य अष्ट सन्ति किल अष्ट सन्ति तत्र भवती पठतु गतयो भवन्ति वित्तस्य गतयो भवन्ति वित्तस्य गतयो भवन्ति वित्तस्य कति नव सो अष्ट and नव पुनः भवान् करोतु ऋषभ so the third line यो न ददाति न भुङ्क्ते कति अष्टः अष्ट यो इति एकं न ददाति तत्र पञ्च अभवत् न षड् भू इति सप्त ते इति तत्र अष्टमम् अस्तु वा संयुक्ताक्षरम् अस्ति परन्तु तत्र ए इति एकः एव स्वरः अष्ट सो अष्ट नव अष्ट भवती पठतु अन्तिमं तस्य तृतीया गतिर्भवेत् नव तस्य तृतीया गतिर्भवेत् you cannot count the अन्तिम हलन्त तकारः तद् कौण्ट् न कुर्मः तेन स्वरः नास्ति तत्र तदर्थमेव तेन नव अभवत् सो अष्ट नव
अष्ट नव सामान्यतया वयं किं पठितवन्तः एतावत् पर्यन्तम् अष्ट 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 पठितवन्तः अत्र तु एकादश सप्तदश प्रथमार्धे सप्तदश द्वितीयार्धे अस्ति अस्तु वा किञ्चित् भिन्नरीत्या भवति एषः श्लोकः अस्तु वा तर्हि अवगतवन्तः किल श्लोकं सो कृपया एतं श्लोकं भवन्तः अस्मिन् सप्ताहे किञ्चित् कण्ठस्थीकुर्वन्तु तर्हि तत्र नूतनवर्षस्य शुभाशयाः गतसप्ताहे तत्र युगादि पर्वदिनम् आसीत् न जानामि भवन्तः चान्द्रमान युगादि कुर्वन्ति वा सौरमान युगादि अद्य अस्ति तत्र एप्रिल् 14 अद्य चान्द्रमान सौरमान युगादि इत्युक्ते नूतनवर्षस्य आरम्भः गत मङ्गलवासरे एप्रिल् 9 चान्द्रमान युगादि आसीत् भवतोः गृहे भवन्तः किं दिनम् आचरन्ति ऋषभ भवतः गृहे नूतनवर्षं कदा भवति भारतीय नूतनवर्षं वयं मन्दिरं गतवन्तः परन्तु which one do you follow चान्द्रमान सौरमान सौरमान इत्युक्ते सोलार् टुडे अस्ति अद्य भवतः मातापितरः कुतः भारते तमिळ्नाडु तर्हि भवताम् अद्य अस्ति अद्य सौरमान युगादि भवताम् अस्तु निखिले मङ्गलवासरे चान्द्रमान अस्तु तर्हि अत्र 1 on 1 सो ऋषभ तु तमिळ्नाडुतः सौरमान युगादि तेषां कृते निखिल आन्ध्रप्रदेशतः चान्द्रमान युगादि तर्हि अत्र युगाब्दः इति वदामः युगाब्दः इत्युक्ते कलियुगे तत्र महाभारतयुद्धं जातं कृष्णस्य अपि सः अपि तत्र तस्य अवतारस्य समाप्तिः अभवत् ततः आरभ्य कलियुगस्य गणना भवति अस्माकं भारतीय पञ्चाङ्गानुसारं सो इदानीं तद् अभवत् 5,000 वर्षाणां पूर्वं वर्षेभ्यः पूर्वं सो तदर्थमेव इदानीं युगाब्द इयर् यु नो व्हाट इट इज 5126 in the western calendar it is 2024 but as per the Bharatiya Panchanga Ganananusaram this is year 5126 Yugabda year and we also have a name for the Samvatsara year it's called Krodhi Nama Samvatsaraha Krodhi name of the year it's a 60-year cycle so there are 60 names are there and it gets repeated every 60 years astu va idanim Krodhi Nama Samvatsarah bhavati astu va so bhavatoh krute bhavatoh गृहे अन्येषां कृते अपि नूतनवर्षस्य शुभाशयाः अस्तु तो तर्हि तत्र ऋषभ भवान् तत्र बाली शिबिरविषये जानाति किल यु नो अबाउट बाली कैम्प so you're coming you should come it will be good I'm deciding June 19th to June 30th so it will be good if you can come निखिले भवती प्रयत्नं करोतु भवती अपि आगच्छतु गन्तुं न शक्नोमि महोदय internship अस्ति वा किम् अस्ति I'm taking classes classes so Rishabh this is the time for you once you get college you will be very busy like Nikhila so it's open to only college students but in your case you are college bound so you can come tatra so कृपया भवान् आगच्छतु सम्यक् भवति कृपया माता पितरौ वदतु गृहे एवं बाली संस्कृत शिबिरं भवति गन्तुम् इच्छामि भवान् मेरिलेण्ड् मध्ये वसति किल अस्तु तर्हि तत्र सूचयतु अहमपि अन्यान् सूचयामि अस्तु वा सम्यक् अनन्तरं that Bali Shibir is one thing the other thing is August 10th and 11th the SAFL alumni meet in Chicago that's a weekend
and all the Saffron alumni, from past years, they are all going to come. We again, it's a Yuva Vibhaga program. Dinadvayam bhavati. Tasya nama asti Camp Dhimahi iti. Camp Dhimahi. Dhimahi itukte ध्यायेम ध्यानं कुर्मः इति तत्र अर्थः. So Camp Dhimahi. भवन्तः प्रायः तत्र गायत्री मन्त्रं जानन्ति किल? तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धीमहि तत्र अथवा अन्य तत्र तादृशमन्त्रेषु अपि भवति. उदाहरणं तत् किं भवति? वासुदेवाय धीमहि तन्नो किं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् इति भगवतः नारायणस्य विषये भवति. तथैव शिवस्य विषये मन्त्रः अस्ति, लक्ष्म्याः विषये मन्त्रः अस्ति इत्यादिकम्. अस्तु वा? धीमहि कैम्प धीमहि इति कृपया भवन्तौ तु आगच्छतामेव. अस्तु वा? सो यद्यपि भवत्याः कार्यम् अथवा क्लासेस् इट्स् ए वीकेंड 10th and 11th only in Chicago. It's easy for you to fly. आगच्छतु. अस्तु वा? निखिले. सो ऋषभ भवान् अपि आगच्छतु. अस्तु तर्हि अत्र वयं मङ्गलश्लोकम् उक्त्वा विरमामः. अस्तु वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शान्ति शान्ति शान्तिः. अस्तु शुभरात्रिः. तत्र पुनः so next week is last class. अस्तु वा? So कृपया आगच्छन्तु. अनन्तरं निखिला, you will have finals right after that, after next week. That's why we are going to have only next week. That's it. 21st is the last class. So all of you come and then think about what to do next. अस्तु वा? शुभरात्रिः. Subhrat. धन्यवाद.